संकटनाशं हनुमते नमः। महाबलं करुणातमं शुभं हनुमते नमः। महाबलं करुणातमं शुभं हनुमते नमः। ॐ मङ्गलकारकं संकटनाशं हनुमते नमः। यदा रामः विभक्तो आसीत् तदा व्यातस्य समर्थनं कृतम्। यदा भक्तः विपत्तौ भवन्ति तदा त्वं सदा तान् तारयसि। महाबलं करुणातमं शुभं हनुमते नमः। महाबलं करुणातमं शुभं हनुमते नमः। ॐ मङ्गलकारकं संकटनाशं हनुमते नमः। त्वं सञ्जीवनीम् आनयन् श्रीलक्ष्मणस्य प्राणान् रक्षितवान् त्वं प्रभो। भक्ते दयालुता कृत्वा षड्मात्रेण मृत्युपरिग्रहात् तं तारयसि। महाबलं करुणातमं शुभं हनुमते नमः। महाबलं करुणातमं शुभं हनुमते नमः। ॐ मङ्गलकारकं संकटनाशं हनुमते नमः। अंजनीस्य प्रियपुत्रः अहिरावणात् श्रीराम लक्ष्मणयोः रक्षितवान्। हनुमत केसरी पुत्रः त्वं लङ्का दग्धः सीताया विषये ज्ञापयति स्म। महाबलं करुणातमं शुभं हनुमते नमः। महाबलं करुणातमं शुभं हनुमते नमः। ॐ मङ्गलकारकं संकटनाशं हनुमते नमः। यदा रामः विभक्तो आसीत् तदा व्यातस्य समर्थनं कृतम्। यदा भक्तः विपत्तौ भवन्ति तदा त्वं सदा तान् तारयसि। महाबलं करुणातमं शुभं हनुमते नमः। महाबलं करुणातमं शुभं हनुमते नमः। ॐ मङ्गलकारकं संकटनाशं हनुमते नमः। त्वं सञ्जीवनीम् आनयन् श्रीलक्ष्मणस्य प्राणान् रक्षितवान् त्वं प्रभो। भक्ते दयालुता कृत्वा षड्मात्रेण मृत्युपरिग्रहात् तं तारयसि। महाबलं करुणातमं शुभं हनुमते नमः। महाबलं करुणातमं शुभं
हनुमते नमः ॐ मङ्गलकारकं सङ्कटनाशं हनुमते नमः। अंजनीस्य प्रियपुत्रः अहिरावणात् श्रीराम लक्ष्मणयोः रक्षितवान्। हनुमत केसरी पुत्रः त्वं लङ्का दत्तः सीताया विषये ज्ञापयति स्म। महाबलं करुणातमं शुभं हनुमते नमः। महाबलं करुणातमं शुभं हनुमते नमः ॐ मङ्गलकारकं सङ्कटनाशं हनुमते नमः। यदा रामः विभक्तौ तदा व्यातस्य समर्थनं कृतम्। यदा भक्तः विपत्तौ भवन्ति तदा त्वं सदा तान् तारयसि। महाबलं करुणातमं शुभं हनुमते नमः। महाबलं करुणातमं शुभं हनुमते नमः ॐ मङ्गलकारकं सङ्कटनाशं हनुमते नमः। त्वं सञ्जीवनीम् आनयन् श्रीलक्ष्मणस्य प्राणान् रक्षितवान् त्वं प्रभो। भक्ते दयालुता कृत्वा षड्मात्रेण मृत्युपरिग्रहात् तं तारयसि। महाबलं करुणातमं शुभं हनुमते नमः। महाबलं करुणातमं शुभं हनुमते नमः ॐ मङ्गलकारकं सङ्कटनाशं हनुमते नमः। अंजनीस्य प्रियपुत्रः अहिरावणात् श्रीराम लक्ष्मणयोः रक्षितवान्। हनुमत केसरी पुत्रः त्वं लङ्का दत्तः सीताया विषये ज्ञापयति स्म। महाबलं करुणातमं शुभं हनुमते नमः। महाबलं करुणातमं शुभं हनुमते नमः ॐ मङ्गलकारकं सङ्कटनाशं हनुमते नमः।
रक्षितवान् त्वं प्रभो भक्ते दयालुता कृत्वा षड्मात्रेण मृत्युपरिग्रहात् तं तार्यसि महाबलं करुणातमं शुभं हनुमते नमः महाबलं करुणातमं शुभं हनुमते नमः ॐ मङ्गलकारकं सङ्कटनाशं हनुमते नमः अंजनीस्य प्रियपुत्रः अहिरावणात् श्रीराम लक्ष्मणयोः रक्षितवान् हनुमत् केसरी पुत्रः त्वं लङ्का दग्धः सीताया विषये ज्ञापयति स्म महाबलं करुणातमं शुभं हनुमते नमः महाबलं करुणातमं शुभं हनुमते नमः ॐ मङ्गलकारकं सङ्कटनाशं हनुमते नमः यदा रामः विभक्तौ तदा व्यातस्य समर्थनं कृतम् यदा भक्तः विपत्तौ भवन्ति तदा त्वं सदा तान् तार्यसि महाबलं करुणातमं शुभं हनुमते नमः महाबलं करुणातमं शुभं हनुमते नमः ॐ मङ्गलकारकं सङ्कटनाशं हनुमते नमः त्वं सञ्जीवनीम् आनयन् श्रीलक्ष्मणस्य प्राणान् रक्षितवान् त्वं प्रभो भक्ते दयालुता कृत्वा षड्मात्रेण मृत्युपरिग्रहात् तं तार्यसि महाबलं करुणातमं शुभं हनुमते नमः महाबलं करुणातमं शुभं हनुमते नमः ॐ मङ्गलकारकं सङ्कटनाशं हनुमते नमः अंजनीस्य प्रियपुत्रः अहिरावणात् श्रीराम लक्ष्मणयोः रक्षितवान् हनुमत् केसरी पुत्रः त्वं लङ्का दग्धः सीताया विषये ज्ञापयति स्म